ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। Narayaneeyam Dashakam 7 Shloka 9. दृष्ट्वा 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 सम्भृत सम्भ्रमः सम्भृत सम्भ्रमः सम्भृत सम्भ्रमः कमलभूः कमलभूः कमलभूः। दृष्ट्वा सम्भृत सम्भ्रमः कमलभूः। दृष्ट्वा सम्भृत सम्भ्रमः कमलभूः। दृष्ट्वा सम्भृत सम्भ्रमः कमलभूः। त्वत्पाद पाथोरुहे त्वत्पाद पाथोरुहे त्वत्पाद पाथोरुहे। दृष्ट्वा सम्भृत सम्भ्रमः कमलभूः। दृष्ट्वा सम्भृत सम्भ्रमः कमलभूः। दृष्ट्वा सम्भृत सम्भ्रम कमलभूः। त्वत्पाद पाथोरुहे त्वत्पाद पाथोरुहे। दृष्ट्वा सम्भृत सम्भ्रमः कमलभूः त्वत्पाद पाथोरुहे। दृष्ट्वा सम्भृत सम्भ्रमः कमलभूस्त्वत्पाद पाथोरुहे। दृष्ट्वा सम्भृत सम्भ्रमः कमलभूस्त्वत्पाद पाथोरुहे। हर्ष आवेश हर्ष आवेश हर्ष आवेश वशं वदः वशं वदः वशं वदः। हर्ष आवेश वशं वदः हर्ष आवेश वशं वदः। हर्षावेश वशं वदः हर्षावेश वशं वदः हर्षावेश वशं वदः। निपतितः निपतितः निपतितः। हर्षावेश वशं वदः निपतितः। हर्षावेश वशं वदः निपतितः। हर्षावेश वशं वदः निपतितः। हर्षावेश वशं वदो निपतितः। हर्षावेश वशं वदो निपतितः। हर्षावेश वशं वदो निपतितः। प्रीत्या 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 कृतार्थी भवन् कृतार्थी भवन् कृतार्थी भवन्। प्रीत्या कृतार्थी भवन् प्रीत्या कृतार्थी भवन् प्रीत्या कृतार्थी भवन्। हर्षावेश वशं वदो निपतितः। हर्षावेश वशं वदो निपतितः। हर्षावेश वशं वदो निपतितः। प्रीत्या कृतार्थी भवन् प्रीत्या कृतार्थी भवन् प्रीत्या कृतार्थी भवन्। हर्षावेश वशं वदो निपतितः। प्रीत्या कृतार्थी भवन्। हर्षावेश वशं वदो निपतितः। प्रीत्या कृतार्थी भवन्। हर्षावेश वशं वदो निपतितः। प्रीत्या कृतार्थी भवन्। दृष्ट्वा सम्भृत सम्भ्रमः कमलभूस्त्वत्पाद पाथोरुहे। हर्षावेश वशं वदो निपतितः। प्रीत्या कृतार्थी भवन्। दृष्ट्वा सम्भृत सम्भ्रमः कमलभूस्त्वत्पाद पाथोरुहे। हर्षावेश वशं वदो निपतितः। प्रीत्या कृतार्थी भवन्। दृष्ट्वा सम्भृत सम्भ्रमः कमलभूस्त्वत्पाद पाथोरुहे। हर्षावेश वशं वदो निपतितः। प्रीत्या कृतार्थी भवन्। जानासि एव जानासि एव जानासि एव जानास्येव जानास्येव जानास्येव। मनीषितं मम मनीषितं मम मनीषितं मम। विभो विभो विभो। मनीषितं मम विभो मनीषितं मम विभो मनीषितं मम विभो। जानास्येव मनीषितं मम विभो जानास्येव मनीषितं मम विभो जानास्येव मनीषितं मम विभो। ज्ञानं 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 तत् आपादय तत् आपादय तत् आपादय तदापादय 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 ज्ञानं तदापादय ज्ञानं तदापादय ज्ञानं तदापादय। ज्ञानास्येव मनीषितं मम विभो जानास्येव मनीषितं मम विभो जानास्येव मनीषितं मम विभो ज्ञानं तदापादय ज्ञानं तदापादय ज्ञानं तदापादय जानास्येव मनीषितं मम विभो ज्ञानं तदापादय जानास्येव मनीषितं मम विभो ज्ञानं तदापादय जानास्येव मनीषितं मम विभो ज्ञानं तदापादय। द्वैत अद्वैत भवत् द्वैत अद्वैत भवत् द्वैत अद्वैत भवत् द्वैताद्वैत भवत् द्वैताद्वैत भवत् द्वैताद्वैत भवत्। स्वरूपपरं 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 द्वैताद्वैत भवत् स्वरूपपरं द्वैताद्वैत भवत् स्वरूपपरं द्वैताद्वैत भवत् स्वरूपपरम् इति आचष्ट इति आचष्ट इति आचष्ट। तं त्वां भजे तं त्वां भजे तं त्वां भजे। द्वैताद्वैत भवत् स्वरूपपरमिति द्वैताद्वैत भवत् स्वरूपपरमिति द्वैताद्वैत भवत् स्वरूपपरमिति आचष्ट तं त्वां भजे आचष्ट तं त्वां भजे आचष्ट तं त्वां भजे। द्वैताद्वैत भवत् स्वरूपपरमिति आचष्ट त्वं त्वां भजे द्वैताद्वैत भवत् स्वरूपपरम् इति आचष्ट तं त्वां भजे द्वैताद्वैत भवत् स्वरूपपरमिति आचष्ट तं त्वां भजे द्वैताद्वैत भवत् स्वरूपपरमिति याचष्ट तं त्वां भजे द्वैताद्वैत भवत् स्वरूपपरम् इत्याचष्ट तं त्वां भजे द्वैताद्वैत भवत् स्वरूपपरमित्याचष्ट तं त्वां भजे। जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैत भवत् स्वरूपपरमिति याचष्ट तं त्वां भजे। जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैत भवत् स्वरूपपरमित्याचष्ट तं त्वां भजे। जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैत भवत् स्वरूपपरमिति याचष्ट तं त्वां भजे। दृष्ट्वा संभृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन्। दृष्ट्वा संभृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन्। दृष्ट्वा संभृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन्। जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैत भवत् स्वरूपपरमिति याचष्ट तं त्वां भजे। जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैत भवत् स्वरूपपरमित्याचष्ट तं त्वां भजे। जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैत भवत् स्वरूपपरमित्याचष्ट तं त्वां भजे। दृष्ट्वा सम्भूतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितो प्रीत्या कृतार्थी भवन्। जानास्येव मनीषितं मम विभो ज्ञानं तदापादय। द्वैताद्वैतभवत्स्वरूपपरमित्याचष्ट तं त्वां भजे। दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन्। जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवत्स्वरूपपरमित्याचष्ट तं त्वां भजे। दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन्। जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवत्स्वरूपपरमिति याचष्ट तं त्वां भजे। दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन्। जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवत्स्वरूपपरमिति आचष्ट तं त्वां भजे। दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन्। जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवत्स्वरूपपरमित्याचष्ट तं त्वां भजे। दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन्। जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवत्स्वरूपपरमित्याचष्ट तं त्वां भजे।